नमामि मातः आमार्वि अद्य वयं किं पठिष्याम अद्य वयं पठिष्याम दिशा निर्देश विषय अस्तु कथम अहं वदामि त्वम् अभिनयं कुरु अस्तु पुरतः पुरतः पृष्ठतः पृष्ठतः वामतः वामतः दक्षिणतः दक्षिणतः ऊपरि ऊपरि अधः अधः इदानीं वद तव पुरतः किं किम् अस्ति मम पुरतः दूरदर्शनम् अस्ति मूर्तिः अस्ति चित्रम् अस्ति क्रीडङ्कानि सन्ति उत्तमं तव पृष्ठतः किम् अस्ति मम पृष्ठतः भित्तिः अस्ति चित्रम् अस्ति घटी अपि अस्ति उत्तमं तव वामतः किम् अस्ति अहं तु न जानामि तव वामतः आवरणपटः अस्ति मम वामतः आवरणपटः अस्ति उत्तमं तव दक्षिणतः किम् अस्ति मम दक्षिणतः पटलम् अस्ति पटले वस्तूनि सन्ति उत्तमं तव उपरि किम् अस्ति मम उपरि व्यञ्जनम् अस्ति व्यञ्जनम् अस्ति क्षम्यताम् तव अधः किम् अस्ति मम अधः भूमिः अस्ति उत्तमं इदानीं वद त्वं किं श्रावयसि अद्य अद्य अहम् एकं संस्कृतगीतं श्रावयामि उत्तमं श्रावय अहं पठामि संस्कृतम् अहं वदामि संस्कृतम् अहं लिखामि संस्कृतम् सदैव सुन्दराक्षरम् सदैव सुन्दराक्षरम् बहु उत्तमं शोभनम् धन्यवाद इदानीम् आवां चलाव पुनर्दर्शना